ये आकाशवाणी दिल्ली है। लीजिए सुनिए माननीय प्रधानमंत्री श्री नरेंद्र मोदी के मन की बात का संस्कृत अनुवाद। मम प्रियाः देशवासिनः, मन की बात प्रसारणे भवतां सर्वेषां पुनरेकवारं हार्दिकं स्वागतम्। अद्य एतस्याः चर्चायाः आरम्भे एव मनोमस्तिष्कयोः नैके भावाः उत्पद्यन्ते। मन की बात इत्यत्र अस्माकं सहकारः स्वीयं नवनवतितमं सोपानं यावत् सम्प्राप्तः। प्रायशः वयं शृणुमः यत् नवनवत्या सम्बद्धं सर्वमपि कार्यजातं कठिनं भवति। क्रिकेट क्रीडायां तु नर्वस् 90 इत्येतम् अत्यन्तं कठिनं क्षणं मन्यामहे। परं यत्र भारतस्य प्रत्येकं जनस्य मन की बात इति मनोगतं भवेत्, तत्रत्या प्रेरणा एव अद्वितीया विलक्षणा च भवति। विषयेऽस्मिन् मम अत्यन्तं प्रसन्नता अस्ति यत् मन की बात इत्यस्य 100तमम् अङ्कम् आदाय देशवासिषु अत्यन्तम् उत्साहः अस्ति। अहं बहून् सन्देशान् प्राप्नुवन् अस्मि। दूरभाषाः अपि आयान्ति। अधुना यदा वयं स्वातन्त्र्यस्य अमृतकालम् आचरन्तः स्मः, नूतनसङ्कल्पैः सह अग्रे सरन्तः स्मः, तदा मन की बात इत्यस्य 100तमायै शृङ्खलायै भवतां परामर्शान् विचारान् च ज्ञातुम् अहम् अपि अत्युत्सुकः अस्मि। भवतां विशिष्टानां परामर्शाणां प्रतीक्षायाम् अस्मि। एवं तु प्रतीक्षा सर्वदा मया क्रियते एव, परम् ऐषमः अत्यन्तं प्रतीक्षाकुलः अस्मि। भवदीयाः इमे परामर्शाः अथ च विचाराः एव एप्रिल् मासस्य 30 दिनाङ्के भविष्यमाणं मन की बात कार्यक्रमं चिरस्मृतिपरं करिष्यन्ति। मम प्रियाः देशवासिनः, मन की बात इत्यत्र वयम् एतादृशानां सहस्रशः जनानां चर्चां कृतवन्तः, ये अपरेषां सेवायै स्वजीवनं समर्पयन्ति। अनेके तादृशाः भवन्ति ये कन्यानां शिक्षायै स्वकीयं समग्रं सेवानिवृत्तेः मानधनं व्ययीकुर्वन्ति। कश्चन स्वकीयस्य पूर्णजीवनस्य अर्जितं द्रव्यं पर्यावरणाय जीवसेवायै च समर्पयति। अस्माकं देशे परमार्थः तथा चिन्त्यते यत्र अन्येषां सुखाय जनाः स्वकीयं सर्वस्वं दातुमपि संकोचं न अनुभवन्ति। अतएव बाल्यावस्थायां शिवि दधीचि सदृशानां देहदानिनां गाथाः अस्मभ्यं श्राविताः। सखायः आधुनिके चिकित्सा विज्ञाने कस्यचित् जीवनरक्षणाय अंगदानं किंचन विशिष्टं माध्यमम् अजायत। कथ्यते यदि काचित् व्यक्तिः मृत्योः अनन्तरं स्वकीयं शरीरदानं करोति, तर्हि एतेन 8-9 वा जनेभ्यः नूतन जीवनस्य संभावना भवति। सन्तोषस्य विषयः एषः यत् अद्य देशे अंगदानं प्रति जागरूकता अपि संवृद्धा। 13-2000तमे वर्षे अस्माकं देशे अंगदानस्य 5,000तोऽपि न्यूनानि प्रकरणानि आसन्। परं 22-2000तमे वर्षे एतानि संवृद्ध्य 15,000तः अपि अधिकानि अभवन्। अंगदातृभिः जनैः तेषां परिवारैः च वास्तविकरूपेण पुण्यार्जनं कृतमिति। सखायः मम मनसि बहुकालतः चिन्तनमासीत् यत् एतादृशैः पुण्यकर्तृभिः सह सम्मिल्य तेषां मन की बात इति मनोगतं जानीयम्, अथ च देशवासिभिः सह एतत् चर्चयेयम्। अतः अद्य मन की बात कार्यक्रमे अस्माभिः सह काचित् स्निग्धायाः पुत्र्याः माता पिता च अत्र युक्तौ स्तः। पितुः नाम श्री सुखबीर सिंह संधुः, अथ च मातुः नाम अस्ति श्रीमती सुप्रीत कौरः। एषः परिवारः पंजाब राज्यस्य अमृतसरे वसते। बहुप्रार्थनानाम् अनन्तरम् एतयोः गृहे अत्यन्तं सुन्दरी कन्या जन्म अलभत। गृहजनैः प्रेम्णा तस्याः नाम अबाबत कौर इति निर्धारितम्। अबाबत इत्यस्य अर्थः भवति अन्येषां सेवया सम्बद्धा, अन्येषां कष्टनिवारणार्थं निरता इति। अबाबत यदा केवलं 39 दिवसीया जाता तदा एव एतं संसारम् अत्यजत्। सुखबीर सिंह संधुवर्येण तत्पत्न्या सुप्रीत कौरवर्यया तेषां परिवारेण च प्रेरणादायकः कश्चन निर्णयः कृतः। एषः च निर्णयः आसीत् 39 दिवसीयायाः पुत्र्याः अंगदानस्य। एतस्मिन् दूरभाषसम्भाषणे अस्माभिः सह वर्तेते सुखबीर सिंहः, तस्य पत्नी च। आयान्तु ताभ्यां सम्भाषयामः। प्रधानमन्त्रीवर्यः: सुखबीर महोदय नमस्ते। सुखबीर महोदय: नमस्ते माननीय प्रधानमंत्रीवर्य, सत श्री अकाल। प्रधानमंत्रीवर्य: सत श्री अकाल महोदय, सत श्री अकाल। सुखबीर महोदय,
अद्य मन की बात इत्यस्य सम्बन्धे चिन्तयन् आसम् तदा अचिन्तयम् यत् अबाबत् पुत्र्याः प्रसङ्गः कियान् प्रेरकः अस्ति इति भवतः मुखात् एव शृणुयाम। यतो हि गृहे यदा पुत्र्याः जन्म भवति तदा तु अनेकान् स्वप्नान् प्रसन्नताः च स्वीकृत्य आयाति, परं पुत्री एतावत् शीघ्रं यदि लोकं त्यजति तदा कियत् भयङ्करं कष्टम् अनुभूयते तस्यापि अनुमानं कुर्वन् अस्मि। येन प्रकारेण भवद्भिः निर्णीतं तद्विषये सर्वं वृत्तजातं ज्ञातुम् इच्छामि। सुखबीर महोदयः, श्रीमन्, भगवता अत्यन्तं सुष्ठु शिशुः अस्मभ्यं दत्तः। अत्यन्तं स्निग्धा कन्या अस्माकं गृहं समागता। तस्याः जन्मनः समनन्तरम् एव ज्ञातं यत् तस्याः मस्तिष्के तादृशः कश्चन नाडीगुच्छः संवृत्तः येन तस्याः हृदयस्य आकारः वर्धमानः अस्ति। वयं तु आश्चर्यान्विताः जाताः यत् शिशोः स्वास्थ्यं तु उत्तमं दृश्यते। अत्यन्तं सुन्दरः शिशुः अस्ति। अत एतावतीं बृहत् समस्यां स्वीकृत्य जन्म अभवत्। आरम्भिकेषु 24 दिनेषु तु शिशुः सामान्यः समतिष्ठत, परं सहसा एव तस्याः हृदयेन कार्यं स्थगितम्। वयं झटिति एव तां चिकित्सालयं प्रति नीतवन्तः। तत्र च चिकित्सकैः हृदयं यथावत् कृतं, परम् एतत् अवगमने कालः गतः यत् कीदृशी सा समस्या आगता येन लघुशिशोः हृदयाघातः अभवत्। चिकित्सार्थं वयं बालां स्वीकृत्य चण्डीगढ स्थितं PGI केन्द्रं गतवन्तः। तत्र साहसपूर्णया तया कन्यया चिकित्सार्थं सङ्घर्षः कृतः, परं रोगः तादृशः आसीत् यस्य चिकित्सा एतस्मिन् लघुवयसि असम्भवा आसीत्। चिकित्सकैः अनेके प्रयासाः कृताः येन सा रक्षिता भवेत्। पुनश्च यदि शिशुः षाण्मासिकः भवति तर्हि शल्यविषये चिन्तनं भवितुम् अर्हति स्म, परं भगवान् किञ्चित् भिन्नम् एव इच्छति स्म। यदा सा केवलं 29 दिवसीया जाता तदा चिकित्सकः अवदत् यत् पुनः एतस्याः हृदयाघातः अभवत्। अधुना आशा अतिन्यूना अस्ति। तदा आवां दम्पती रुदन्तौ एतं निर्णयम् अकुरुताम्। आवाम् अपश्याव सा कियता साहसेन एतत् सर्वं सम्मुखीकृतवती। वारं वारम् एतादृशम् अनुभूयते स्म यद् अधुना अन्तिमश्वासः भवेत्, परं प्रयत्नं कुर्वती सा पुनः प्राणान् स्वीकुर्वती दृष्टा। आवाभ्यां विचारितम् एतस्याः जन्मनः कश्चन उद्देश्यः अस्ति एव। यदा चिकित्सकैः अन्तिमे नैराश्यं प्रकटितं तदा आवाभ्यां निर्णीतं यत् किमर्थं न एतस्याः कन्यायाः अङ्गदानं कुर्याव इति। कदाचित् अन्यस्य कस्यचित् जीवने प्रकाशः आगच्छेत्। तदनन्तरम् आवाभ्यां PGI केन्द्रस्य प्राशासनिकभवने सम्पर्कः साधितः। अथ च तैः आवां बोधितौ यत् एतावत् लघुशिशोः केवलं किड्नी इति वृक्कः एव स्वीकर्तुं शक्यः। परमात्मना साहसं दत्तम्। अथ गुरोः नानक साहिब वर्यस्य दर्शनमस्ति येन आवाम् एनं निर्णयं स्वीकृतवन्तौ। प्रधानमन्त्रीवर्यः, महोदय, गुरुभिः याः शिक्षाः प्रदत्ताः ताः भवन्तः जीवितवन्तः। सुप्रीतवर्या तत्र अस्ति किं? तया सम्भाषणं शक्यते वा? सुखबीर महोदय, आम् श्रीमन्। सुप्रीतवर्या, हरिः ओम्। प्रधानमन्त्रीवर्य, सुप्रीतवर्ये, अहं भवतीं प्रणमामि। सुप्रीतवर्या, नमस्कारः श्रीमन्, नमस्कारः। श्रीमन्, एतत् नः गर्वाय यत् भवान् आवाभ्यां सह सम्भाषणं करोति। प्रधानमन्त्रीवर्यः, भवत्या एतावत् बृहत् कार्यं कृतम्, अथ अहं मन्ये देशः यदा एतत् सर्वं श्रोष्यति तदा बहवः कस्यचित् अपेक्षितस्य जीवनं रक्षितुम् अग्रे आगमिष्यन्ति। अबाबत् पुत्र्याः एतत् योगदानम् अत्यन्तम् उपकाराय अस्ति महोदये। सुप्रीतवर्या, श्रीमन्, एतत् अपि गुरुनानक बादशाह वर्यस्य आशीर्वादः अस्ति येन एतादृश निर्णयस्य स्वीकरणाय साहसं दत्तम्। प्रधानमन्त्रीवर्यः, गुरुकृपां विना किमपि भवितुम् एव न अर्हति। सुप्रीतवर्या, निश्चप्रचं महोदय। प्रधानमन्त्रीवर्यः, सुखबीरवर्य, यदा भवान् चिकित्सालयम् अगमिष्यत् अथ एतत् हृदयविदारकं वृत्तं चिकित्सकमुखेन अश्रोष्यत् तदनन्तरम् अपि भवन्तौ स्वस्थमनसा एतावन्तं बृहन्निर्णयं कथं स्वीकुरुताम्? गुरूणां शिक्षा तु अस्ति एव येन भवतोः मनसोः उदारः अयं विचारः उद्भूतः। अथ च सत्यमेव अबाबत् पुत्र्याः यः अर्थः सामान्यभाषया कथ्यते सहायकः एव भवति। एतत् कार्यं कृतं तत्क्षणम् अहं श्रोतुम् इच्छामि। सुखबीर महोदयः, वस्तुतः अस्माकं किञ्चन पारिवारिकं मित्रम् आसीत् प्रिया महोदया।
सा स्वीयम् अङ्गदानं कृतवती। ततः अपि प्रेरणां प्राप्तवन्तौ। तस्मिन् समये अचिन्तयावः यत् इदं शरीरं तु पञ्चतत्त्वेषु विलीनं भविष्यति। यदा कश्चन परलोकं गच्छति तदा तस्य शरीरम् अग्निना दाह्यते, आहोस्वित् भूमेः अधः स्थाप्यते। परं तस्य अङ्गानि यदि कस्यचित् प्रयोगाय भवन्ति चेत् तर्हि उपकाराय एव भवेत्। अथ च तस्मिन् समये गर्वानुभूतिः अभवत् यदा चिकित्सकेन सूचितौ यत् भवतोः पुत्री भारतस्य सर्वतः अल्पवयस्का अङ्गदात्री अस्ति, यस्याः अङ्गस्य सफलम् अङ्गप्रत्यर्पणं जातम्। तदा तु आवयोः शिरः गर्वोन्नतः अजायत। यन्नाम वयं स्वपितॄणाम् एतत् वयः पर्यन्तं न कर्तुं शक्तवन्तः तत् एषा लघ्वी कन्या अल्पदिनेषु एव कृतवती। अथ इतोपि अधिकं यत् अद्य भवता सह एतस्मिन् विषये वार्ता जायमाना अस्ति। वयम् अत्यन्तं गौरवम् अनुभवन्तौ स्वः। प्रधानमन्त्रीवर्यः: सुखबीर महोदय, अद्य भवतः पुत्र्याः केवलम् अङ्गमात्रं जीवितमिति नास्ति। भवतः पुत्री मानवतायाः अमरगाथायाः अमरयात्रित्वेन संवृत्ता। स्वशरीरस्य अंशमाध्यमेन सा अद्यापि उपस्थिता अस्ति। एतस्मै उत्कृष्टकार्याय अहं भवन्तं भवदीयां श्रीमतीं भवतः सम्पूर्णं परिवारं च वर्धापयामि। सुखबीर महोदयः: धन्यवादाः श्रीमन्। सखायः: अङ्गदानार्थं सर्वथा महत्साहसम् एतदेव भवति यत् परलोकं गच्छता अपि कस्यचित् उपकारः भवेत्, कस्यचित् जीवनं रक्षितं भवेत्। ये जनाः कस्यचित् अङ्गदानस्य प्रतीक्षां कुर्वन्ति ते जानन्ति यत् प्रतीक्षायाः प्रतिफलं कियत् कठिनं भवति। एतस्यां स्थितौ यदा कश्चन अङ्गदाता देहदाता वा लभते तस्मिन् साक्षात् ईश्वरस्य स्वरूपम् एव दृश्यते। झारखण्ड वास्तव्या स्नेहलता चौधरी अपि एतादृशी एव आसीत्, यया ईश्वरं भूत्वा अन्येभ्यः जीवनं दत्तम्। 63 वर्षीया स्नेहलता चौधरी वर्या स्वकीयं हृदयं वृक्कं यकृत् च दत्त्वा इहलोकतः गता। अद्य मन की बात प्रसारणे तस्याः पुत्रः भाई अभिजीत चौधरी अस्माभिः सह अस्ति। आयां तु तदीयेन मुखेन एव शृणुमः। प्रधानमन्त्रीवर्यः: अभिजीत महोदय नमस्कारः। अभिजीत वर्यः: प्रणमामि श्रीमन्। प्रधानमन्त्रीवर्य: अभिजीत महोदय, भवान् तादृश्या मातुः पुत्रः अस्ति यया भवते जन्म दत्तम्। तेन सहैव स्वमृत्योः अनन्तरम् अपि सा अनेकेभ्यः जनेभ्यः जीवनं दत्तवती। अभिजीतवर्य, पुत्ररूपेण भवान् अवश्यं गर्वम् अनुभवन् स्यात्। अभिजीतवर्य: आं महोदय। प्रधानमन्त्रीवर्य: भवान् स्वमातुविषये ज्ञापयतु, कासु परिस्थितिषु अङ्गदानस्य निर्णयः तया स्वीकृतः। अभिजीतवर्यः: सरायकेला इत्याख्यः कश्चन लघुग्रामः अस्ति झारखण्डराज्ये। तत्र मम माता पिता च निवसन्तौ आस्ताम्। एषा विगतेभ्यः 25 वर्षेभ्यः प्रतिदिनं प्रातः भ्रमणार्थं गच्छति स्म। अथ स्वकीयायाः दिनचर्यायाः अनुसारेण प्रातः 4 वादने प्रातः भ्रमणाय प्रस्थिता। तस्मिन् समये केनचित् मोटर् बैक् चालकेन पृष्ठतः घट्टनं कृतं, येन सा अपतत्। शिरसि च अधिकः आघातः जातः। त्वरितम् एव वयं तां सरायकेला स्थितं सदर चिकित्सालयं प्रति नीतवन्तः, यत्र च चिकित्सकः तस्याः प्राथमिकम् उपचारं कृतवान्। परं रक्तम् अधिकम् एव प्रवहत् आसीत्। सा च प्रतिक्रियारहिता जायमाना आसीत्। झटिति वयं टाटा इत्यस्य मुख्य चिकित्सालयं प्रति तां नीतवन्तः। तत्र तस्याः शल्यम् अभवत्। 48 होराणां पर्यवेक्षणानन्तरं चिकित्सक महोदयः उक्तवान्, अत्र तु सम्भावना न्यूना अस्ति। तदनन्तरं वयं तां विमानेन दिल्लीस्थं एम्स् चिकित्सालयम् आनीतवन्तः। अत्र तस्याः सप्तानाम् 8 वा दिनानां चिकित्सा प्रावर्तत। अनन्तरं पर्यवेक्षणे सम्यक् आसीत्, परं सहसा एव तस्याः रक्तचापः अधोगतः। अनन्तरं च ज्ञातं यत् तस्याः मस्तिष्कम् एव मृतम्। चिकित्सकः अस्मभ्यम् औपचारिकं विवरणं वदन् आसीत्, परम् अङ्गदानविषये स्वपितरं कदाचित् बोधयितुं न शक्तवन्तः। अस्माकं चिन्तनम् आसीत् यत् सः एतं विषयं नाङ्गीकरिष्यति। अतः तस्य मस्तिष्कात् वयम् अङ्गदानस्य विषयम् अपसारयितुम् इष्टवन्तः। यदा वयं सामान्यतया अङ्गदानविषये कथितवन्तः तदा सः उक्तवान्, तव मातुः एतदर्थं बलवती इच्छा आसीत्, अतः अस्माभिः एतत् कारणीयम् एव। अस्माकं तु निरुत्साहः आसीत्, यतो हि तदा ज्ञातम् आसीत् यत् मातरं रक्षितुं न शक्ष्यामः। परं यदा एषा अङ्गदानचर्चा आरब्धा तदा काचित् सकारात्मकता अनुभूता। अनुक्षणं च परितः सकारात्मकं वातावरणम् इव अभासत।
तां चर्चां कुर्वन्तः रात्रौ 8 औपचारिकी चर्चा अभवत्। अपरस्मिन् दिने वयम् अङ्गदानं कृतवन्तः। अत्र मातुः चिन्तनम् अत्यन्तं महत् अवर्तत। सा आरम्भतः एव नेत्रदानं तत्सम्बद्धेषु सामाजिककार्येषु सक्रिया आसीत्। कदाचित् एतत् विचार्य एव वयम् एतं निर्णयं कर्तुं शक्तवन्तः। अथ मम पितुः यः निर्णयः आसीत् एतस्मिन् प्रकरणे तेन कारणेन अपि एतत् सर्वम् अभवत्। प्रधानमन्त्रीवर्यः: तर्हि कति जनानाम् उपयोगाय अभवन् अङ्गानि? अभिजितवर्यः: एतस्याः हृदयस्य वृक्कद्वयस्य यकृतः नेत्रयोः च अर्पणम् आसीत्, तर्हि 4 जनेभ्यः जीवनं प्रापितं, 2 च नेत्रं प्राप्तम्। प्रधानमन्त्रीवर्यः: अभिजितवर्य, भवतः पिता माता च उभावपि प्रणम्य स्तः। अहं तौ प्रणमामि। भवतः पित्रा एतस्मिन् महत् निर्णये भवतां परिवारजनानां नेतृत्वं कृतम्। एतत् वास्तविकरूपेण अत्यन्तं प्रेरकम् अस्ति। अहं मन्ये यत् माता तु माता एव भवति। माता स्वयमपि प्रेरणा एव भवति। परं माता याः परम्पराः अनुसरन्ति गच्छति ताः आगामिभ्यः सन्ततिभ्यः महत् शक्तिभूताः जायन्ते। अङ्गदानाय भवतः मातुः प्रेरणा अद्य समग्रं देशं यावत् प्रसृता जायते। भवताम् एतस्मै पवित्रकार्याय महत्कार्याय च भवदीयं समग्रपरिवारं वर्धापयामि। अभिजितवर्य, धन्यवादः। स्वपितरं प्रति मम प्रणामम् अवश्यं निवेदयतु इति। अभिजितवर्य: अवश्यं श्रीमन्, धन्यवादाः। सखायाः 39 दिवसीया अबाबत् कौरः स्यात्, 63 वर्षीया स्नेहलता चौधरी वा, एतादृशाः दानवीराः अस्मान् जीवनस्य महत्त्वं बोधयित्वा प्रयान्ति। अस्माकं देशे अद्य एतादृशाः बहुसंख्याकाः याचितारः सन्ति ये स्वस्थ जीवनस्य आशायां कस्यचित् अङ्गदातुः प्रतीक्षां कुर्वन्ति। अहं सन्तुष्टः अस्मि। यदङ्गदानं सुलभं कर्तुं प्रोत्साहयितुं च अखिलदेशे समाननीतेः कार्यं प्रवर्तमानं वर्तते। अस्यां दिशायां राज्यानां निवसावधि सम्बद्धं नियमम् अपाकर्तुमपि निर्णीतमस्ति, येन अधुना कोऽपि रोगी देशस्य कस्मिन्नपि राज्ये गत्वा अङ्गप्राप्त्यर्थं पञ्जीकरणं कारयितुं शक्ष्यति। सर्वकारेण अङ्गदानस्य कृते 65 वर्षाणाम् आयुसीमानमपि निरस्तीकर्तुं निर्णीतमस्ति। एतेषु प्रयासेषु सत्सु अहं देशवासिनः अध्यर्थयामि यद् अङ्गदातारः अधिकाधिकायां संख्यायाम् अग्रे आगच्छेयुः। भवतः एकः निर्णयः अनेकेषां जनानां जीवनं रक्षितुं शक्नोति, जीवनं सन्धारयितुं शक्नोति। मम प्रियाः देशवासिनः, एषः नवरात्रिकालः, शक्तिपूजनकालः। अद्य भारतस्य यत् सामर्थ्यं नवरीत्या उद्भवति तस्मिन् अस्माकं महिलाशक्तेः महती भूमिका वर्तते। नातिचिरम् एतादृशाः अनेके दृष्टान्ताः अस्माकं पुरतः आगताः। भवद्भिः सामाजिकमाध्यमेषु एशिया क्षेत्रस्य प्रथमा महिला लोको पायलट इति सुरेखा यादव महोदया अवश्यं दृष्टा भवेत्। सुरेखा महोदया अपरं कीर्तिमानं स्थापयन्ती वन्दे भारत एक्सप्रेस इति द्रुतयानस्य अपि प्रथमा महिला लोको पायलट सञ्जाता। अस्मिन्नेव मासे निर्मातुः गुनीत मोगा, निर्देशिका कार्तिकी गोन्साल्विस् चेत्यनयोः वृत्तचित्रेण एलिफेंट विस्परर्स इत्यनेन ऑस्कर पुरस्कारं जित्वा देशस्य नाम सुकीर्तितम्। देशस्य कृते अन्या उपलब्धिः भाभा परमाणु शोध केन्द्रस्य वैज्ञानिकया भगिन्या ज्योतिर्मयी मोहन्त्यापि अर्जिता अस्ति। ज्योतिर्मयी महाभागया रसायनशास्त्रस्य रसायन अभियान्त्रिक्याः च क्षेत्रयोः IUPAC इत्यस्य विशेष पुरस्कारः अवाप्तः। अस्य वर्षस्य आरम्भे भारतस्य 29 वर्गीयेण महिला क्रिकेट दलेन T20 विश्वचषकं जित्वा नूतनेतिहासः रचितः। भवन्तः यदि राजनीतिकक्षेत्रे पश्यन्ति तर्हि एकः नूतनारम्भः नागालैण्ड प्रदेशे सञ्जातः। नागालैण्ड प्रदेशे विगतेषु 75 वर्षेषु प्रथमवारं 2 महिला विधायिके विजयं प्राप्य विधानसभायां प्राप्तवत्यौ। तयोरेका नागालैण्ड सर्वकारे मन्त्रिपदमपि प्राप्तवती। एवं हि राज्यवास्तव्यै प्रथमवारम् एका महिला मन्त्रिवर्या अवाप्ता अस्ति। सखायाः कतिपयदिनपूर्वमहं ताभिः अपि वीरकन्याभिः सम्मिलितवान् याः तुर्कीये देशे विनाशक भूकम्पस्य अनन्तरं जनानां साहाय्यार्थं गतवत्याः। ताः NDRF दले समाविष्टाः आसन्। तासां साहसं कौशलं च सम्पूर्णविश्वे प्रशंस्यमानमस्ति।
भारतेन संयुक्तराष्ट्रस्य अभियानान्तर्गतं शान्तिबलेषु महिला विशिष्टसमूहानामपि नियोजनं विहितमस्ति। अद्य देशस्य कन्याः तिसृषु अपि सेनासु स्वीयशौर्यस्य ध्वजम् उत्थापयन्ति। ग्रुप कैप्टन शालिजा धामी यौध्री एकांशे आदेशक नियुक्तेः प्राप्तकर्त्री प्रथमा महिला वायुसेनाधिकारी जाता अस्ति। असौ प्रायशः 300 होराणाम् उड्डयनानुभवं धारयति। तथैव भारतीय सेनानां शौर्यस्विनी कैप्टन शिवा चौहानः सियाचिन क्षेत्रे नियुक्ता प्रथमा महिला अधिकारी अस्ति। सियाचिन क्षेत्रे यत्र मासत्रयं यावत् तापमानं शून्यतोपि 60 अंशं न्यूनतरं जायते तत्र एषा मासत्रयं यावत् नियुक्ता भविष्यति। सखायः एषा सूचिः एतावता दीर्घा अस्ति यदत्र तेषां सर्वेषां चर्चापि कठिना अस्ति। एतादृशाः सर्वाः महिलाः अस्माकं पुत्र्यः अद्य भारतस्य च स्वप्नानां कृते ऊर्जास्पदीभूताः सञ्जाताः। नारी शक्तेः एषा ऊर्जा विकसित भारतस्य प्राणवायुः अस्ति। मम प्रियाः देशवासिनः, अद्यत्वे सम्पूर्ण विश्वे स्वच्छतायाः नवीकरणीयायाः च ऊर्जायाः विषये बहु चर्चा भवति। यदाहं विश्वजनैः मिलामि तदा ते अस्मिन् क्षेत्रे भारतस्य अभूतपूर्व सफलतायाः विषये अवश्यं चर्चां कुर्वन्ति। भारतं विशेषतः सौरोर्जा क्षेत्रे यथा वेगेन अग्रे सरति तत् स्वतः एव महती उपलब्धिः अस्ति। भारतीयास्तु शताब्देभ्यः सूर्येण विशेष सम्बन्धं सन्धारयन्ति। अस्मासु सूर्यस्य शक्तिविषये यथा वैज्ञानिकबोधाः सूर्यपूजायाः परम्पराः च अवर्तन्त तथा अन्यत्र दुर्लभाः एव सन्ति। अहं प्रसन्नोऽस्मि यत् अद्यत्वे प्रत्येकं देशवासी सौरोर्जायाः महत्त्वम् अवगच्छति। स्वच्छोर्जायाः च कृते स्वीय योगदानमपि कर्तुम् उत्सुकः अस्ति। सर्वेषां प्रयासस्य एषैव भावना अद्य भारतस्य सौराभियानम् अग्रे नयति। महाराष्ट्रस्य पुणे नगरे एतादृशेन एव प्रयासेन ममावधानम् आकृष्टम्। अत्र MSR ऑलिव आवास समित्या निर्णीतमस्ति यत् ते आसाम्प्रतं पेयजलम्, उन्नयनिं, प्रकाश इत्यादीनि सामान्य प्रयोगस्य वस्तूनि च केवलं सौरशक्त्या एव चालयिष्यन्ति। तदनन्तरम् अस्मिन् समाजे सर्वैः सम्भूय सौरपटलानां स्थापना विहिता। साम्प्रतम् एतेभ्यः सौरपटलेभ्यः प्रतिवर्षं प्रायः 90,000 किलोवाट् घण्टामिता विद्युत् उत्पद्यते। अनेन प्रतिमासं प्रायः 40,000 रूप्यकाणां रक्षणं भवति। अस्य धनरक्षणस्य लाभः आवास समितेः सर्वे जनाः प्राप्नुवन्ति। सखायः पुणे इव दमनदीवयोः यः दिवः अस्ति, यश्च पृथक् जनपदः वर्तते, तत्रत्यैः जनैरपि एकम् अद्भुतं कार्यं प्रदर्शितम्। भवन्तः ज्ञातवन्तः स्युः यत् दीवः सोमनाथं निकषा अस्ति। दीवः भारतस्य प्रथमः जनपदः जातः यत्र दिवसावधौ सर्वेषाम् आवश्यकतानां सम्पादनार्थं 100% स्वच्छोर्जायाः उपयोगः क्रियते। दीवस्य एतस्याः सफलतायाः मन्त्रः अपि सम्भूय प्रयासः एव अस्ति। कदाचिदत्र विद्युत् उत्पादनार्थं संसाधनानां वैकल्यम् अवर्तत। एतस्य आह्वानस्य समाधानार्थं जनैः सौरशक्त्याः विकल्पः स्वीकृतः। अत्र अनुर्वर भूमौ अनेक भवनेषु च सौरपटलानि स्थापितानि। एतेभ्यः पटलेभ्यः दीवनगरे दिवाकाले आवश्यकतायाः अधिकतरं विद्युदुत्पादनं सम्पाद्यते। अनेन सौरसंयन्त्रेण विद्युत्क्रये व्ययमाने धने प्रायः 52 कोटि रूप्यकाणां रक्षणमपि भवति। अनेन पर्यावरणस्यापि बहुरक्षणं जातम्। सखायः पुणे दीवनगराभ्यां यत् प्रदर्शितमस्ति तादृशाः प्रयासाः अन्येषु स्थानेषु अपि सम्पाद्यन्ते। एतेन ज्ञायते यद् वयं भारतीयाः पर्यावरणस्य प्रकृतेः च विषये कियन्तः संवेदनशीलाः स्मः। अस्माकं च देशः कथं भावी सन्ततीनां कृते अतीव जागृतः अस्ति। अहमेतादृशानां सर्वेषां प्रयासानां कृते हृदयेन अभिवादयामि। मम प्रियाः देशवासिनः, अस्माकं देशे कालान्तरेण स्थिति परिस्थितीनां चानुसारेण अनेकाः परम्पराः विकसिताः जायन्ते। एताः परम्पराः अस्माकं संस्कृतेः सामर्थ्यं वर्धयन्ति, तस्यै च नित्यनूतनां प्राणशक्तिमपि अर्पयन्ति। कतिपयमासपूर्वम् एतादृशी एव एका परम्परा काशीनगरे आरब्धा।
काशी-तमिळ संगमम् इत्यवसरे काशी-तमिळ-प्रदेशयोः शताब्देभ्यः प्रवर्तमानानाम् ऐतिहासिक-सांस्कृतिक-सम्बन्धानाम् उत्सवः आचरितः। एक भारतं श्रेष्ठ भारतम् इत्यस्य भावना अस्माकं देशं दृढयति। यदा वयं परस्परं जानीमः, अवगच्छामः च तर्हि ऐक्यस्य एषः भावः प्रबलतरः जायते। एकतायाः एतया एव भावनया आगामि मासे गुजरातस्य विभिन्नेषु भागेषु सौराष्ट्र-तमिळ संगमम् इत्यायोज्यते। सौराष्ट्र-तमिळ संगमम् एप्रिल मासस्य 17तः 30 दिनं यावत् प्रचलिता। मन की बात प्रसारणस्य केचन श्रोतारः अवश्यं चिन्तयन्तः स्युः यद् गुजरातस्थितस्य सौराष्ट्रस्य तमिळनाडुना सह कीदृशः सम्बन्धः इति। वस्तुतः शताब्दपूर्वं सौराष्ट्रस्य बहवः जनाः तमिळनाडुदेशस्य विभिन्नेषु भागेषु अन्तरिताः जाताः। एते जनाः अद्यापि सौराष्ट्री तमिळ इति नाम्ना ज्ञायन्ते। अद्यत्वेपि तेषां भोजनपानेषु, जीवनशैल्यां, सामाजिकसंस्कारेषु च सौराष्ट्रस्य किञ्चित् बिम्बं लक्ष्यते। अस्य आयोजनस्य विषये तमिळनाडुतः बहुभिः जनैः मह्यं प्रशंसापत्राणि लिखितानि। मदुरैवासी श्री जयचन्द्रन् अतीव भावुकं वृत्तं लिखितवान्। तेन उक्तं यत् सहस्रवर्षेभ्यः अनन्तरं प्रथमवारं केनचित् सौराष्ट्रतमिळयोः एतेषां सम्बन्धानां विषये चिन्तितमस्ति। सौराष्ट्रतः आगत्य तमिळनाडुप्रदेशे निवसतां जनानां चिन्ता विहिता अस्ति। जयचन्द्रन् महोदयस्य वचनानि सहस्राणां तमिळ भगिनी भ्रातॄणां च अभिव्यक्तिः अस्ति। सखायः मन की बात श्रोतृभ्यः असमसम्बद्धाम् एकां वार्तां सूचयितुम् इच्छामि। एषापि एक भारतं श्रेष्ठ भारतम् इति भावं सुदृढयति। भवन्तः सर्वे जानन्ति यद् वयं वीरलासित बोरफुकन महाभागस्य 400मितां जयन्तीम् आमानयामः। वीरलासित बोरफुकन वर्यः अन्यायकर्तुं मुगल शासनात् गुवाहाटीं स्वतन्त्राम् अकारयत्। देशः अद्यस्य महतः योद्धुः अदम्य साहसेन परिचितः जायते। कतिपयदिनपूर्वं लासित बोरफुकन वर्यस्य जीवनाधारितस्य निबन्धलेखनस्य अभियानम् आरब्धम्। एतद् ज्ञात्वा भवन्तः आश्चर्यचकिताः भविष्यन्ति यदस्य कृते प्रायः 45 लक्षमिताः जनाः निबन्धान् प्रेषितवन्तः। भवन्तः एतदपि ज्ञात्वा प्रसन्नाः भविष्यन्ति यत् इदानीम् एतत् गिनीज अभिलेखेषु अंकितमस्ति। प्रसङ्गेऽस्मिन् सर्वाधिकम् आह्लादकरम् अस्ति यत् वीरलासित बोरफुकन विषये जनैः प्रेषिता एते निबन्धाः प्रायः 23 विविधभाषासु लिखिताः सन्ति। एतासु असमिया भाषया सहैव जनैः हिंदी, आंग्ल, बांग्ला, बोडो, नेपाली, संस्कृत, संथाली इत्यादि भाषासु अपि निबन्धाः प्रेषिताः सन्ति। अस्मिन् प्रयासे सहभागिनां सर्वेषामपि जनानाम् अहं हृदयेन प्रशंसां करोमि। मम प्रियाः देशवासिनः, यदापि कश्मीरस्य श्रीनगरस्य वा चर्चा भवति तदा अस्माकं मनसि सर्वप्रथमं तस्य उपत्यकानां डल सरोवरस्य च चित्रम् उद्भवति। अस्मासु प्रत्येकं डल सरोवरस्य दृश्यानाम् आनन्दम् अनुभवितुम् इच्छति। परं डल सरोवरस्य विषये एकं विशिष्ट रहस्यम् अस्ति। डल सरोवरः स्वादिष्टानां कमलकाण्डानां कृते अपि प्रसिद्धः अस्ति। देशस्य विभिन्नेषु स्थानेषु पद्मकाण्डानि भिन्ननामभिः ज्ञायन्ते। कश्मीरे तानि नादरु इत्युच्यन्ते। कश्मीरस्य नादरूणाम् अभियाचनानि सततं वर्धमानानि सन्ति। एताम् अपेक्षां दृष्ट्वा डल सरोवरे नादरु संवर्धनं कुर्वद्भिः कृषकैः एकं FPO इति संघटितमस्ति। अस्मिन् FPO मध्ये प्रायः 50-200मिताः कृषकाः सम्मिलिताः सन्ति। अद्य एते कृषकाः स्वीयं नादरुं विदेशेभ्यः अपि प्रेषयन्ति। किञ्चित् कालपूर्वम् एतैः कृषकैः स्वीयं पैण्यद्वयं UAE देशं प्रति प्रेषितमस्ति। एतया सफलतया कश्मीरस्य नाम तु उज्ज्वलं भवत्येव। शतशः कृषकेभ्यः आयवर्धनम् अपि जायते। सखायः कश्मीर जनानां कृषि संबद्धः एतादृशः एव अन्यः प्रयासः अद्यत्वे स्वीय सफलतायाः सुगन्धं प्रसारयति। भवन्तः अवश्यं चिन्तयन्तः स्युः यदहं सफलतायाः सुगन्धमिति किमर्थं वदामि। विषयः एव गन्धस्य अस्ति। वस्तुतः जम्मू कश्मीरस्य डोडा जनपदे भदरवाह आख्यं मण्डलं वर्तते। अत्रत्याः कृषकाः दशकेभ्यः मक्का इति धानान्नस्य पारम्परिककृषिं कुर्वन्ति स्म।
परन्तु केचन कृषकाः किमपि भिन्नं कर्तुं चिन्तितवन्तः। तैः पुष्पकृषि अर्थात् पुष्पसंवर्धनं प्रति ध्यानं केन्द्रितम्। अद्यत्वे अत्र प्रायः 2,500 कृषकाः लेवेण्डर् कृषिं कुर्वन्ति। एतेभ्यः केन्द्रसर्वकारस्य एरोमा मिशन् इत्यनेनापि साहाय्यम् उपपाद्यते। एतया नूतनया कृषिपरम्परया कृषकाणां धनार्जने महती वृद्धिः सञ्जाता अस्ति। अद्यत्वे च लेवेण्डरेण साकं तेषां साफल्यस्य गन्धः अपि सुदूरं प्रसृतः अस्ति। सखायाः, यदा कश्मीरस्य चर्चा भवेत्, कमलस्य चर्चा वा भवेत्, पुष्पस्य सुगन्धस्य वा चर्चा भवेत्, तर्हि कमलपुष्पे उपविष्टायाः मातुः शारदायाः स्मरणम् अतीव स्वाभाविकं भवति। कतिपयदिनपूर्वमेव कुपवाड़ा जनपदे मातुः शारदायाः भव्यमन्दिरस्य लोकार्पणं जातम्। एतत् मन्दिरं तस्मिन्नेव मार्गे निर्मितमस्ति यतः कदाचित् शारदापीठं द्रष्टुं गच्छन्ति स्म जनाः। अस्य मन्दिरस्य निर्माणे स्थानीयजनैः बहु साहाय्यं कृतमस्ति। अहम् अस्य शुभकार्यस्य कृते जम्मूकश्मीरजनानां बहुवर्धापनं व्याहरामि। मम प्रियाः देशवासिनः, मन की बात प्रसारणे साम्प्रतम् एतावदेव। अग्रिमे समये मन की बात प्रसारणस्य 100तमे प्रकरणे मेलनं भविता। भवन्तः स्वीयानि उपक्षेपणानि अवश्यं प्रेषयन्तु। अस्मिन् मार्च मासे वयं होलीतः नवरात्रिपर्यन्तम् अनेकेषु पर्वसु उत्सवेषु च व्यापृताः अभवाम। पवित्रः रमजान मासः अपि आरब्धः। आगामिषु दिनेषु श्रीरामनवमी महोत्सवः अपि आगम्यमानः अस्ति। अनन्तरं महावीर जयन्ती, गुड फ्राइडे, ईस्टर प्रभृतीनि आगमिष्यन्ति। एप्रिल मासे वयं भारतस्य द्वयोः महापुरुषयोः जन्मदिवसम् अपि आचरामः। एतौ महापुरुषौ महात्मा ज्योतिबा फुले, बाबा साहेब अम्बेडकरः च स्तः। एताभ्यां महापुरुषाभ्यां समाजे भेदभावं दूरीकर्तुम् अपूर्वं योगदानं कृतम्। अद्य स्वतन्त्रतायाः अमृतवेलायाम् अस्माकं कृते एतादृशेभ्यः महज्जनेभ्यः अधिगमनस्य, प्रेरणाग्रहणस्य च आवश्यकता वर्तते। अस्माभिः स्वकर्तव्यं पुरतः स्थापनीयमस्ति। सखायः, अस्मिन् समये केषुचित् स्थानेषु कोरोना व्याधिः अपि वर्धमानः अस्ति। अतः भवद्भिः सावधानं व्यवहर्तव्यम्। स्वच्छतायाः चापि पालनं कर्तव्यम्। अग्रिमे मासे मन की बात प्रसारणस्य 100तमे प्रकरणे वयं पुनः मेलिष्यामः। तावत्पर्यन्तं मां सौप्रस्थानिकं व्याहरन्तु। धन्यवादः। नमस्कारः। अभी आप माननीय प्रधानमंत्री श्री नरेंद्र मोदी के मन की बात का संस्कृत अनुवाद सुन रहे थे। ये कार्यक्रम आकाशवाणी के दिल्ली केंद्र से प्रसारित किया गया।